श्री हरि अष्टोत्तर शतनामावलिः। ॐ हरये नमः। ॐ नारायणाय नमः। ॐ विष्णवे नमः। ॐ वासुदेवाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ दामोदराय नमः। ॐ केशवाय नमः। ॐ श्रीधराय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ जनार्दनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ अच्युताय नमः। ॐ अनन्ताय नमः। ॐ अधोक्षजाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ उपेन्द्राय नमः। ॐ चक्रपाणये नमः। ॐ शारङ्गपाणये नमः। ॐ गदाधराय नमः। ॐ शङ्खधराय नमः। ॐ गरुडध्वजाय नमः। ॐ पीताम्बराय नमः। ॐ लक्ष्मीपतये नमः। ॐ श्रीनिवासाय नमः। ॐ मुकुन्दाय नमः। ॐ मुरारये नमः। ॐ मधुसूदनाय नमः। ॐ देवकीनन्दनाय नमः। ॐ यशोदानन्दनाय नमः। ॐ जगन्नाथाय नमः। ॐ जगदीशाय नमः। ॐ विश्वम्भराय नमः। ॐ विश्वरूपाय नमः। ॐ विश्वात्मने नमः। ॐ दीनबन्धवे नमः। ॐ भक्तवत्सलाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ सत्यनारायणाय नमः। ॐ श्रीनारायणाय नमः। ॐ योगेशाय नमः। ॐ योगनिद्रापतये नमः। ॐ पद्मगर्भाय नमः। ॐ श्रीवत्सलाञ्छनाय नमः। ॐ कौस्तुभधराय नमः। ॐ वनमालिने नमः। ॐ अचिन्त्याय नमः। ॐ अव्यक्ताय नमः। ॐ सनातनाय नमः। ॐ परब्रह्मणे नमः। ॐ परात्पराय नमः। ॐ परमेश्वराय नमः। ॐ श्रीकृष्णाय नमः। ॐ रामचन्द्राय नमः। ॐ हयग्रीवाय नमः। ॐ नरसिंहाय नमः। ॐ वराहाय नमः। ॐ कूर्माय नमः। ॐ मत्स्याय नमः। ॐ बुद्धाय नमः। ॐ कल्किने नमः। ॐ धर्मसंस्थापकाय नमः। ॐ गोपालाय नमः। ॐ गोवर्धनधारिणे नमः। ॐ पार्थसारथये नमः। ॐ दयामयाय नमः। ॐ करुणासागराय नमः। ॐ अचिन्त्यशक्तये नमः। ॐ अनिर्देश्यवपुषे नमः। ॐ सर्वव्यापिने नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वशक्तिमते नमः। ॐ शान्ताय नमः। ॐ शाश्वताय नमः। ॐ अनामयाय नमः। ॐ निर्गुणाय नमः। ॐ सगुणाय नमः। ॐ निरञ्जनाय नमः। ॐ आनन्दमूर्तये नमः। ॐ चिदानन्दरूपाय नमः। ॐ लक्ष्मीकान्ताय नमः। ॐ कमलनयनाय नमः। ॐ कमलापतये नमः। ॐ शरण्याय नमः। ॐ भक्तप्रियाय नमः। ॐ प्राणनाथाय नमः। ॐ जगत्पतये नमः। ॐ आदिदेवाय नमः। ॐ महादेवाय नमः। ॐ देवदेवाय नमः। ॐ चतुर्भुजाय नमः। ॐ सहस्रशीर्ष्णे नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपादे नमः। ॐ त्रिलोकनाथाय नमः। ॐ भक्तार्तिहराय नमः। ॐ जगत्साक्षिणे नमः। ॐ पुरुषाय नमः। ॐ अन्तर्यामिने नमः। ॐ हृदयवासिने नमः। ॐ यज्ञभोक्त्रे नमः। ॐ यज्ञपुरुषाय नमः। ॐ श्रीधराधिपाय नमः। ॐ जगदुद्धारकाय नमः। ॐ मोक्षप्रदाय नमः। ॐ श्रीहरिनारायणाय नमः। ॐ हरये नमः। ॐ नारायणाय नमः। ॐ विष्णवे नमः। ॐ वासुदेवाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ दामोदराय नमः। ॐ केशवाय नमः। ॐ श्रीधराय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ जनार्दनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ अच्युताय नमः। ॐ अनन्ताय नमः। ॐ अधोक्षजाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ उपेन्द्राय नमः। ॐ चक्रपाणये नमः। ॐ शारङ्गपाणये नमः। ॐ गदाधराय नमः। ॐ शङ्खधराय नमः। ॐ गरुडध्वजाय नमः। ॐ पीताम्बराय नमः। ॐ लक्ष्मीपतये नमः। ॐ श्रीनिवासाय नमः। ॐ मुकुन्दाय नमः। ॐ मुरारये नमः। ॐ मधुसूदनाय नमः। ॐ देवकीनन्दनाय नमः। ॐ यशोदानन्दनाय नमः। ॐ जगन्नाथाय नमः। ॐ जगदीशाय नमः। ॐ विश्वम्भराय नमः। ॐ विश्वरूपाय नमः। ॐ विश्वात्मने नमः। ॐ दीनबन्धवे नमः। ॐ भक्तवत्सलाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ सत्यनारायणाय नमः। ॐ श्रीनारायणाय नमः। ॐ योगेशाय नमः। ॐ योगनिद्रापतये नमः। ॐ पद्मगर्भाय नमः। ॐ श्रीवत्सलाञ्छनाय नमः। ॐ कौस्तुभधराय नमः। ॐ वनमालिने नमः। ॐ अचिन्त्याय नमः। ॐ अव्यक्ताय नमः। ॐ सनातनाय नमः। ॐ परब्रह्मणे नमः। ॐ परात्पराय नमः। ॐ परमेश्वराय नमः। ॐ श्रीकृष्णाय नमः। ॐ रामचन्द्राय नमः। ॐ हयग्रीवाय नमः। ॐ नरसिंहाय नमः। ॐ वराहाय नमः। ॐ कूर्माय नमः। ॐ मत्स्याय नमः। ॐ बुद्धाय नमः। ॐ कल्किने नमः। ॐ धर्मसंस्थापकाय नमः। ॐ गोपालाय नमः। ॐ गोवर्धनधारिणे नमः। ॐ पार्थसारथये नमः। ॐ दयामयाय नमः। ॐ करुणासागराय नमः। ॐ अचिन्त्यशक्तये नमः। ॐ अनिर्देश्य वपुषे नमः। ॐ सर्वव्यापिने नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वशक्तिमते नमः। ॐ शान्ताय नमः। ॐ शाश्वताय नमः। ॐ अनामयाय नमः। ॐ निर्गुणाय नमः। ॐ सगुणाय नमः। ॐ निरञ्जनाय नमः। ॐ आनन्दमूर्तये नमः। ॐ चिदानन्दरूपाय नमः। ॐ लक्ष्मीकान्ताय नमः। ॐ कमलनयनाय नमः। ॐ कमलापतये नमः। ॐ शरण्याय नमः। ॐ भक्तप्रियाय नमः। ॐ प्राणनाथाय नमः। ॐ जगत्पतये नमः। ॐ आदिदेवाय नमः। ॐ महादेवाय नमः। ॐ देवदेवाय नमः। ॐ चतुर्भुजाय नमः। ॐ सहस्रशीर्ष्णे नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपादे नमः। ॐ त्रिलोकनाथाय नमः। ॐ भक्तार्तिहराय नमः। ॐ जगत्साक्षिणे नमः। ॐ पुरुषाय नमः। ॐ अन्तर्यामिने नमः। ॐ हृदयवासिने नमः। ॐ यज्ञभोक्त्रे नमः। ॐ यज्ञपुरुषाय नमः। ॐ श्रीधराधिपाय नमः। ॐ जगदुद्धारकाय नमः। ॐ मोक्षप्रदाय नमः। ॐ श्रीहरिनारायणाय नमः। ॐ हरये नमः। ॐ नारायणाय नमः। ॐ विष्णवे नमः। ॐ वासुदेवाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ दामोदराय नमः। ॐ केशवाय नमः। ॐ श्रीधराय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ जनार्दनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ अच्युताय नमः। ॐ अनन्ताय नमः। ॐ अधोक्षजाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ उपेन्द्राय नमः। ॐ चक्रपाणये नमः। ॐ शारङ्गपाणये नमः। ॐ गदाधराय नमः। ॐ शङ्खधराय नमः। ॐ गरुडध्वजाय नमः। ॐ पीताम्बराय नमः। ॐ लक्ष्मीपतये नमः। ॐ श्रीनिवासाय नमः। ॐ मुकुन्दाय नमः। ॐ मुरारये नमः। ॐ मधुसूदनाय नमः। ॐ देवकीनन्दनाय नमः। ॐ यशोदानन्दनाय नमः। ॐ जगन्नाथाय नमः। ॐ जगदीशाय नमः। ॐ विश्वम्भराय नमः। ॐ विश्वरूपाय नमः। ॐ विश्वात्मने नमः। ॐ दीनबन्धवे नमः। ॐ भक्तवत्सलाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ सत्यनारायणाय नमः। ॐ श्रीनारायणाय नमः। ॐ योगेशाय नमः। ॐ योगनिद्रापतये नमः। ॐ पद्मगर्भाय नमः। ॐ श्रीवत्सलाञ्छनाय नमः। ॐ कौस्तुभधराय नमः। ॐ वनमालिने नमः। ॐ अचिन्त्याय नमः। ॐ अव्यक्ताय नमः। ॐ सनातनाय नमः। ॐ परब्रह्मणे नमः। ॐ परात्पराय नमः। ॐ परमेश्वराय नमः। ॐ श्रीकृष्णाय नमः। ॐ रामचन्द्राय नमः। ॐ हयग्रीवाय नमः। ॐ नरसिंहाय नमः। ॐ वराहाय नमः। ॐ कूर्माय नमः। ॐ मत्स्याय नमः। ॐ बुद्धाय नमः। ॐ कल्किने नमः। ॐ धर्मसंस्थापकाय नमः। ॐ गोपालाय नमः। ॐ गोवर्धनधारिणे नमः। ॐ पार्थसारथये नमः। ॐ दयामयाय नमः। ॐ करुणासागराय नमः। ॐ अचिन्त्यशक्तये नमः। ॐ अनिर्देश्यवपुषे नमः। ॐ सर्वव्यापिने नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वशक्तिमते नमः। ॐ शान्ताय नमः। ॐ शाश्वताय नमः। ॐ अनामयाय नमः। ॐ निर्गुणाय नमः। ॐ सगुणाय नमः। ॐ निरञ्जनाय नमः। ॐ आनन्दमूर्तये नमः। ॐ चिदानन्दरूपाय नमः। ॐ लक्ष्मीकान्ताय नमः। ॐ कमलनयनाय नमः। ॐ कमलापतये नमः। ॐ शरण्याय नमः। ॐ भक्तप्रियाय नमः। ॐ प्राणनाथाय नमः। ॐ जगत्पतये नमः। ॐ आदिदेवाय नमः। ॐ महादेवाय नमः। ॐ देवदेवाय नमः। ॐ चतुर्भुजाय नमः। ॐ सहस्रशीर्ष्णे नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपादे नमः। ॐ त्रिलोकनाथाय नमः। ॐ भक्तार्तिहराय नमः। ॐ जगत्साक्षिणे नमः। ॐ पुरुषाय नमः। ॐ अन्तर्यामिने नमः। ॐ हृदयवासिने नमः। ॐ यज्ञभोक्त्रे नमः। ॐ यज्ञपुरुषाय नमः। ॐ श्रीधराधिपाय नमः। ॐ जगदुद्धारकाय नमः। ॐ मोक्षप्रदाय नमः। ॐ श्रीहरिनारायणाय नमः। श्रीहरि अष्टोत्तरशतनामावलिः श्रीहरिनारायणार्पणमस्तु।